मित्रेभ्यः भवतां च भवतीनां हार्दिकम् अभिनन्दनं स्वागतं च कारयामि अहम् अद्य दिवसीय संलापशालायां यथा अधुना एका बहु उत्तमा शृङ्खला चलायमाना वन्दे गुरु परम्परा इति शृङ्खला चलायमाना अस्ति अस्माकं विवक्षुगणे तस्यां शृङ्खलायाम् एव अद्य अस्माकं चर्चायाः केन्द्रे विषयाः सन्ति षड् दर्शन रचनाकारः ये ऋषयः ये मुनयः हे महान् पुरुषाः अस्माकं आस्तिक दर्शनानां निर्माणं कृतवन्तः सृजनं कृतवन्तः तेषां विषयज्ञानार्थमेव अद्य दिवसीय संलापशाला समर्पिता अस्ति। अद्य अस्माकं किञ्चित् भारतीय दर्शनं प्रति अस्माकं ज्ञानं भविष्यति, अस्माकं परिचयम् अपि भविष्यति। भारतस्य पार्श्वे दर्शनमेव अस्ति, दर्शन अतिरिच्य भारतस्य पार्श्वे किमपि नास्ति इति अपि अद्य वयं ज्ञानस्य प्रयासं करिष्यामः। कियत् दर्शनं महत्त्वपूर्णम् अस्ति अस्माकं भारतवर्षे च अस्माकं ज्ञानपरम्परायाम्। अस्तु मित्राणि, अधुना अस्माकं ध्येयमन्त्रेण कक्षा प्रारप्स्यते। नमस्कृत्य तु वाग्देवीं ध्येयमन्त्रेण हि आरभे विवक्षुगणनाम्नाहं वन्दे संस्कृतमातरं पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम् संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम्। भवतां सर्वेषां हार्दिकं स्वागतम् अस्ति। अस्मासु अस्माकं गुरुतुल्यः गुरुस्वरूपः मार्गदर्शकः पौड्वाल महोदयः अपि समागतः अस्ति। अहं पौड्वाल महोदयं प्रति स्वप्रणमान् प्रस्तौमि इति। मित्राणि, यदा वयं दर्शन इति शब्दं शृणुमः तर्हि एव मनसि एषः कोलाहलः व्याप्तः भवति। कोऽस्ति दर्शनः? किमस्ति दर्शनं? का अस्य दर्शनस्य परिभाषा? आधुनिक समये तु डिपार्ट्मेंट ऑफ फिलॉसफी एव सर्वत्र चलायमानम् अस्ति, किन्तु किं दर्शन फिलॉसफी अस्ति वा? तो इति अपि वारं वारं चर्चायाः केन्द्रे अस्ति एव। तो जनाः वा विद्वांसः अधुना तो निष्कर्षे सन्ति यत् दर्शन फिलॉसफी नास्ति। ये अपि भारतीय शब्दावल्यः सन्ति तेषाम् एकं भिन्नम् अर्थम् अस्ति। ते सर्वे भिन्न अर्थकं शब्दाः सन्ति। आङ्ग्लेन सह तेषां कमपि तुलना वयं कर्तुं शक्नुमः अपि न इति एव परिभाषा अस्ति। मित्राणि, दर्शन इति पदस्य एक व्युत्पत्ति आगच्छति दृश्यते अनेन इति दर्शनम्। अर्थात येन बहु त्रयः विषयाः सन्ति। एकमस्ति दर्शनम्, एकमस्ति दृष्टि, एकमस्ति द्रष्टा। द्रष्टा पश्यति, द्रष्टा पश्यति, द्रष्टा दर्शनं करोति। केन माध्यमेन? दृष्टि माध्यमेन। यावत् पर्यन्तम् अस्माकं पार्श्वे दृष्टिः न भविष्यति वयं दर्शनं कर्तुं न शक्नुमः। अत एव एते त्रयोः पदयोः त्रयाणां पदानां प्रयोगः वयं कस्मिन् स्थाने एव कुर्मः। द्रष्टा दर्शनं दृष्टिः। अर्थात दृश्यते अनेन इति दर्शनं। यस्मात् वा येन माध्यमेन अस्माकं दर्शनं भवितुं शक्यते तेषां सर्वेषां नामानि दर्शनमेव अस्ति। अधुना दर्शनस्य कथा कस्य करणीया? एकस्य पुष्पस्य दर्शनं करणीयं वा? एकस्य मानवस्य दर्शनं करणीयं वा? न। एते सर्वे लौकिकविषयाः। एतेषां सर्वेषां दर्शनं तु सर्वे जनाः कर्तुं शक्नुवन्ति।
ये विषयाः येषां दर्शनं सामान्यजनाः न कर्तुं शक्नुवन्ति। वयं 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 किञ्चित् परिश्रमं कृत्वा साधनां कृत्वा योग इत्यादि अनेक विधिनां प्रयोगं कृत्वा वयं स्व आन्तरिक यात्रां कुर्मः। अन्ते गत्वा पश्यामः अहं कोऽस्मि, मम जीवनस्य कारणं किम् अस्ति, अहमत्र किमर्थम् अस्मि, मम अस्तित्वं किम् अस्ति इत्येषां सर्वेषां प्रश्नानाम् उत्तरम् अन्वेषणमेव दर्शनम् अस्ति इत्येव भारतीय दर्शनस्य परिभाषा अपि विद्यते। मित्राणि, यदि अहं संक्षिप्त रूपेण भवतः कृते संक्षिप्तीकरणं करिष्यामि तर्हि भारतवर्षे दर्शनस्य शाखाद्वयं दृश्यते। एका अस्ति आस्तिक दर्शनं, द्वितीया अस्ति नास्तिक दर्शनं। बहुकाल यावत् एतस्मिन् वर्षे विवादः आसीत्, कोऽस्ति आस्तिकः, कः अस्ति नास्तिकः। बहुकाल पर्यन्तं विवादः जातः। अधुना अपि यदा वयं स्मरामः, बालकाल यावत् वा स्कूल महाविद्यालयेषु अस्माकम् इति एव गतिः आसीत्, यः जनाः ईश्वरे विश्वासं कुर्वन्ति ते आस्तिकाः भवन्ति, ये ईश्वरे विश्वासं न कुर्वन्ति ते नास्तिकाः भवन्ति। अनेन विचारेण सह वयमपि अस्माकं महाविद्यालये आगतवन्तः। किन्तु महाविद्यालये आगत्य अस्माकं पार्श्वे एका नूतना दृष्टिः आगता कि न, आस्तिकस्य परिभाषा भिन्ना अस्ति। आस्तिकस्य परिभाषा अस्ति वेदेषु यस्य प्रत्ययः, प्रत्ययार्थात् श्रद्धा विश्वासः, यस्य श्रद्धा विश्वासः वेदेषु अस्ति सः आस्तिकः अस्ति। और वेद निंदिको नास्तिकः, यः वेदानां निन्दां करोति वा वेदान प्रमाण रूपेण न स्वीकरोति, स्व शब्दस्य प्रमाण रूपेण वेदान न स्वीकरोति, ते सर्वे नास्तिकः इति श्रेष्ठा परिभाषा महर्षि मनुना प्रतिपादितम् अस्ति। एतस्यां परिभाषायामेव खण्डद्वयं जातम्, आस्तिक दर्शनः, नास्तिक दर्शनश्च। आस्तिक दर्शने षड्दर्शनानि सन्ति, सांख्य योग न्याय वैशेषिक उत्तर मीमांसा पूर्व मीमांसा। अपि च नास्तिक दर्शने अस्ति चार्वाक बौद्ध जैन। अहं सम्पूर्णं न वदिष्यामि, भवन्तः अपि अत्र आगच्छन्तु, किञ्चित् किञ्चित् वदन्तु, अग्रे गत्वा अहमपि यत् किञ्चित् जानामि अहं वदिष्यामि। अस्तु, अस्मासु विराजमन्तं कन्हैया भ्रातरं प्रति मया निवेद्यते, कृपया अत्र आगच्छतु, यत् किञ्चिदपि भवान् षड् महर्षीणां विषये जानाति, ये आस्तिक दर्शनानां प्रवक्तारः सन्ति, वा यत् किञ्चिदपि विवक्षा अस्ति, कृपया आगत्य अस्माकं मध्ये वदतु इति निवेदनम्। नमः सर्वेभ्यः। मम ध्वनिः आगतः? आम्, श्रूयते। न्याय दर्शनस्य प्रणेता अस्ति आचार्य गौतम। वैशेषिक दर्शनस्य प्रणेता अस्ति कणाद। और वेदांत दर्शन प्रणेता अस्ति व्यास। मीमांसा प्रणेता अस्ति जैमिनी। एतस्य संक्षिप्त परिचयम् अस्ति, परन्तु सर्वविदितम् अस्ति यत् एकं विवादं सर्वत्र बहु प्रचलिता अस्ति दार्शनिकाः मतेन यत् न्याय एवं वैशेषिकं संक्षेपं कारणं यत् ते भौतिक वर्णनमपि बहु प्रचलिता एतस्य दर्शनमस्ति। अस्तु अणु परमाणु महाभूत पदार्थ अपि च, परन्तु सांख्य योग दर्शनस्य मुख्य विषयम् अस्ति ईश्वरस्य प्रतिपादनमपि।
अस्तु वेदांत मीमांसा वेदांत अपि सर्वे जानीतः ब्रह्मसूत्रम् अपि प्रापितवान् मीमांसा अपि यज्ञ कर्म अपि सांख्य सांख्य दर्शनस्य सांख्यकारिका अस्तु अस्तु बहु विवादाः सन्ति बहु विवादः किं कारणं सांख्यदर्शनस्य प्रणेता कपिल अन्यत्र कथयति न्यायदर्शनस्य प्रणेता गौतम अन्यत्र कथयति वैशेषिक अन्यत्र कथयति नास्ति अन्यत्र अन्यत्र न कथयति अपितु सर्वे षड् दर्शनस्य प्रणेता एकं तत्त्वं विविध विविध रूपेण विविध मार्गेण व्याख्या व्याख्या करोति नहीं हाँ करोति तर्हि किंचित विद्वानः कथितवान् यत् न्याय न्याय अपि तु न्यायकारिका न्यायकारिका एवं अभावं तत्त्वं मन्यते गौतमपि षड् षड् पदार्थ वर्तते परन्तु अभावपि एकं अतिरिक्त पदार्थं मन्यते परन्तु अद्य अद्यतनकाले नवीन नवीन दर्शनं बहु प्रचलिता अस्ति द्वे विभागम् अस्ति प्राचीन दर्शनम् अपि षड् दर्शनं नव दर्शनम् अस्ति सांख्यकारिका और तर्क भाषा तर्क संग्रह इनका क्या नाम है अर्थ अर्थ संग्रह अपि च विविध विविध दर्शनाः सन्ति मम मतः स्वमतः अस्ति येषु विविध विविध भाष्यरूपेण व्याख्यारूपेण बहु विवादम् अस्ति न न सांख्य योग न्याय न्याय वैशेषिक आदि परस्परं मतभेदः अस्ति परन्तु सांख्यकारिका तर्क भाषा इत्यादि इत्यादि मतभेदाः सन्ति अस्तु एतस्य विवाद विषयं नास्ति परन्तु एतस्य रिसर्च विषयम् अस्ति यत् किं कारणं विविध विविध शाखा वर्तते यत् दर्शनम् एकम् अस्ति परन्तु एकम् उद्देश्यम् अस्ति ईश्वरस्य स्थापना प्रकृति स्थापना जीवतत्त्वं स्थापना तर्हि त्रिमतं स्थापना सन्ति विविध मार्गेण अन्य मार्गेण अस्ति परन्तु तत्त्व एकं दर्शनम् अस्ति तर्हि धन्यवाद महोदय अहं किञ्चित् वदामि धन्यवाद बहु बहु धन्यवाद कन्हैया महोदय भवान् संक्षिप्त रूपेण सर्वेषु विषयेषु सर्वदर्शनेषु स्वस्वविषयमत्र स्थापना कृतवान् अपि च स्वमन्तव्यः अपि अत्र स्थापितः आम् इति अस्ति इति एव न केवलं यथा वयं नास्तिक यदा वयं वदामः न कि भवान् नास्तिक अस्ति तर्हि एका एका अनुभूति भवति कि भवान् वक्तुम् इच्छति अहं नकारात्मक अस्मि तो ते ये त्रय दर्शन मतावलम्बिनः सन्ति बौद्ध जैन अपि च चार्वाक ते अग्रे आगत्य उक्तवन्तः किमर्थम् अस्माकं कृते भवन्तः नास्ति कथयन्ति वयं नास्तिक न स्मः अस्माकम् एका भिन्ना सत्ता अस्ति परिभाषा दानस्य उपायद्वयमस्ति एका उपायमस्ति कन्हैया भ्राता परस्नातक मध्ये पठति सम्यक्तया संस्कृतं वदति कन्हैया भ्राता वह यः सः अस्ति यः आदर्शः नास्ति तो इति न यदि नकारात्मक परिभाषा अस्ति
अपि च नास्तिक इति यदा वयम् उक्तवन्तः तर्हि निश्चयेन इति किञ्चित् नकारात्मक परिभाषा एव अस्माभिः दत्ता आसीत्। यतोहि मनुः दत्तवान्, अतः ये जनाः वेदेषु विश्वासं न कुर्वन्ति, तो मनुः उक्तवान् ते सर्वे नास्तिकाः। वेदनिन्दकोः नास्तिकाः सन्ति। ये जनाः वेदानां निन्दां कुर्वन्ति ते सर्वे नास्तिकाः सन्ति। आम कन्हैया भैया। तो अहं एक वाक्यं ददामि। बौद्ध महावीर बौद्ध अपि नास्तिक अर्थात वेद निंदक नास्ति, परंतु बौद्ध शिष्य बुद्ध अपि ना बौद्ध जो दर्शन है, बुद्ध नास्तिक नहीं है, यानी वेद को नहीं मानते ऐसा नहीं है। जो बौद्ध है, तो जहां से बौद्ध दर्शन निकला, वो वेदों को नहीं मानते। तो इसमें बहुत अंतर है। हाँ जैन महावीर जैन तो मानते हैं, लेकिन जैन दर्शन उनको नहीं मानता, ये बड़ा अंतर है। और बाकी चार बात तो हाँ, जान महत्वपूर्ण बात एतत् बहु महत्वपूर्णं महत्व सर्वदर्शनां ते कदापि निन्दां न कृतवन्तः। ते कदापि, यतोहि ते केवलम् उक्तवन्तः अस्माकं प्रमाण स्वरूपं वेदाः न सन्ति। हाँ, वयं प्रेरणा अन्यत्र स्वीकरोमि। यथा सांख्य कथयति कि अहं प्रेरणा तु वेदात् स्वीकरोमि, ते कथितवन्तः न, अस्माकं प्रेरणा वेदात् न आगच्छति। किन्तु तेषाम् एतत् मन्तव्यं न आसीत् अग्रे गत्वा मनुस्मृते होलिकां करोतु, वेदानां होलिकां करोतु इति मन्तव्यं न आसीत्। एतादृशी एतादृशी वेदानां महिमा अस्ति, तस्य किमपि कारणं तु अस्ति एव। अत एव पुस्तकस्य पठनं कृत्वा तस्य खण्डनं मण्डनं भवेत्, न तु होलिकादहनं भवेत्। तो इति अपि भारतीयपरम्परा एव अस्ति। अस्तु, तर्हि वयं पश्यामः अस्माकं षड्दर्शनानाम् एकमेकं मुख्यपुस्तकम् अस्ति। सांख्ययोग योग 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 दर्शनस्य पुस्तकं किं, मुख्य पुस्तकं किं? योगसूत्रं। केन विरचितं? तर्हि महर्षि पतञ्जलिना विरचितं। तो इति अस्ति। न्याय इत्यस्य कः, न्याय इत्यस्य पुस्तकं किं? तर्हि प्रश्नः अस्ति न्यायसूत्रं। तो केन विरचितं? तर्हि कपिल अस्ति खलु? गौतम गौतमेन विरचितं। तत् तथा वैशेषिक अस्ति, वैशेषिक। तो वैशेषिक इत्यस्य किं पुस्तकं? तो वैशेषिक सूत्रं। केन विरचितं? कणाद मुनिना विरचितम् अस्ति। तर्हि अस्ति पूर्वमीमांसा, तस्य अस्ति पूर्वमीमांसा सूत्रस्य रचनाकारः अस्ति जैमिनी। अहं चिन्तयामि महर्षि जैमिनी अस्ति। कः अस्ति कन्हैया भ्राता? आम जैमिनी एव। वेदांत जैमिनी है ना? न पूर्वमीमांसा। पूर्वमीमांसा पूर्वमीमांसा। पूर्वमीमांसा तर्हि उत्तर मीमांसा अर्थात वेदान्तस्य प्रवर्तकः तु वादरायणः वेदव्यासः अस्ति, किन्तु तस्य पूर्वमीमांसायाः विभजनं प्रवर्तकः व्यासमहर्षि विभजनं कृतवान्, परन्तु तस्य व्याख्यानं तस्य सूत्रं जैमिनी महर्षि एव लिखितम्। इति। व्यासमहर्षि तु ब्रह्मसूत्रं लिखितवान्, तत्तु उत्तरमीमांसा। और अन्तिमः अस्ति अस्माकं वेदान्त साक्षात् वेदव्यासेन वादराय। तो इति अस्ति। अधुना एकं महत्वपूर्णः बिन्दुः अस्ति, यत् अस्माकं षड् दर्शनेषु एकं युग्मं दृश्यते। अर्थात् सांख्य अपि च सांख्ययोग द्वयोः विषये एका समानता। अत एव सांख्ययोगः युग्मः अस्ति, एकस्मिन् स्थाने एव भवति। बहु समानता अस्ति सांख्ययोगे। न्यायवैशेषिक मध्ये बहु समानता अस्ति, तर्हि एव पूर्वमीमांसा उत्तरमीमांसा अपि। तो युग्मरूपी वयं वक्तुं शक्नुमः, ते सर्वदा एकेन सह एव निवासं कुर्वन्ति एव। तत्र अस्ति वैशेषिक।
तो यत् किञ्चिदपि न्यायदर्शने लिखितमस्ति तत् सर्वं वैशेषिकदर्शने अपि अस्ति, किन्तु वैशेषिकदर्शने एकम् अधिकं पदार्थमस्ति। तस्य पदार्थस्य नाम अस्ति अभावः, न तस्य पदार्थस्य नाम अस्ति विशेषः। तस्मात् विशेष पदार्थात् एव तस्य दर्शनस्य नाम अस्ति वैशेषिक इति अस्ति। इतस्मात् कारणात् एव तो तस्य प्रवर्तकः कर्णाद अस्ति। अपि च कर्णाद रसायनशास्त्रस्य प्रवर्तकः मुनिः। यतः किञ्चिदपि आधुनिक समये रसायन विद्यासु भवति तेषां सर्वेषां विवेचनं तत्र कृतमस्ति न्यायसूत्रेषु वैशेषिकसूत्रेषु कर्णादेन गौतमेन च कृतमस्ति। अस्तु, अग्रे अहम् एतस्मिन् विषये वार्तां करिष्यामि यत् न्यायवैशेषिकदर्शनस्य द्वयोः सङ्गमात् वयं किं किं प्राप्तवन्तः, यथा तर्कसङ्ग्रहः, तर्कभाषा इत्येतां पुस्तकानां रचना न्यायवैशेषिकद्वयोः मेलनं कारणात् अभवत् अस्ति। अस्तु, अधुना अहं पौडवाल महोदयं प्रति निवेदनं करोमि, कृपया आगत्य स्वविचारान् प्रस्तौतु। धन्यवादः। अहम् अधिकं न जानामि, तर्हि अहं तस्य स्ट्रक्चर् जानामि, तदेव कनय्य महोदय सम्यक् वदति एव। तर्हि एकं प्रथमम् अस्ति आस्तिकं नास्तिकम् इति। तो नास्तिक इत्युक्ते येषां कृते चैतन्यमिति वस्तु नास्ति, तदेव ईश्वर इति नास्ति। तद् प्रथमं तु विभजनं द्वयम् अस्ति। यदा सर्वं इत्युक्ते सर्वं ज्ञानमेव। तस्य विभाजनं द्वयं करोतु चेत् एकमस्ति आङ्ग्ले कथ्यते सेक्युलर्, एकमस्ति स्पिरिचुवल्। सेक्युलर् इत्युक्ते भौतिकं, यत्किमपि बाह्ये द्रष्टुं शक्नोमि, मम ज्ञानेन्द्रियं द्रष्टुं शक्नोमि, तत्सर्वं सेक्युलर् नालेज् एव। तो मेटीरियल् सैन्स् इति वदितुं शक्नुमः। तो अन्यत् अस्ति स्पिरिचुवल् सैन्स् इति। स्पिरिचुवल् सैन्स् इत्युक्ते आत्मीयम् आत्मीयज्ञानम् एकमस्ति, भौतिकज्ञानम्। आत्मीयज्ञानमस्ति तत्सर्वं तु आस्तिकः, अन्यत् सर्वं तु नास्तिकः। नास्तिकां कृते तु आत्मीयता नास्ति एव, तदेव कारणेन आस्तिकम् इति वदति। तो प्रथमं तु आस्तिकं नास्तिकं। तो आस्तिके नास्तिके अस्ति चार्वाकः बुद्धः, आस्तिके अस्ति महावीर जैन, अन्यत् सर्वं तर्कशास्त्र, सांख्यशास्त्र, वेदं सर्वं, पूर्वमीमांसा उत्तरमीमांसा एतत् सर्वं। तो नास्तिकानां कृते तु सत्यम् इत्युक्ते यत् जगत् अस्ति, मम देहम् अस्ति, तदेव सत्यमस्ति। अन्यत् कोऽपि नास्ति। परन्तु आस्तिकां कृते तु एक परमसत्यमस्ति, तदेव ब्रह्म या किमपि कथितुं शक्नुमः, कान्शियस्नेस् इति। तदेव अस्ति आस्तिक नास्तिकस्य भेदः। तस्य नास्तिक दर्शने चार्वाक बुद्ध एव द्वयमस्ति प्राधान्यं। तो चार्वाकां कृते तु समानमेव, तेषां कृते कोऽपि चैतन्यमिति वस्तु नास्ति। एतदेव कारणेन ते तु बहु नास्तिकवादी एव। तेषां कृते तु एकजीवनमेव अस्ति। तस्य तो कुतः ते आगतः, तो कुतः गच्छत, तस्य they don't know where it comes from, where it goes.
तेषाम् अन्वेषणमपि न करोतु। मम जीवनं लब्धः तस्य कथं आनन्दं ग्रहणीयं तदेव तस्य उद्देशमस्ति। तो तेषां तेषां कृते एक शरीरमेव प्रधानमस्ति। तो शरीरस्य कृते भोक्ता कर्ता ज्ञाता एतत् त्रयमेव, अन्यत् किमपि नास्ति। तो भौतिकदर्शने किञ्चित् व्यत्यासमस्ति। तस्य तेषाम् अन्य नाम अस्ति अस्तित्ववादिनः। असत्वादिनः। किमर्थम् असत्वादिनः? तेषां कृते परमात्मसत्यं नास्ति एव। शरीरमेव जगतेव सत्यमस्ति। अन्यत् अस्ति क्षणिकविज्ञानवादिनः। तेषां अकार्डिङ्ग् टु देम् एतत् सर्वं तु वृत्ति वृत्ति एवर् चेञ्जिङ्ग् सीरीस् आफ् फ्लिक्। मध्ये तावत् नास्ति। तेषां कृते तु ते वेदस्य खण्डनं कृतवान्, परन्तु ये अल्टिमेट् ट्रूत् परमार्थसत्यमस्ति तस्य खण्डनं न कृतवान् ते। एतदस्ति तर्हि षड्दर्शन इत्युक्ते चार्वाकः बुद्धः द्वयमपि नास्तिक। तदनन्तरं चार्वाक बुद्ध इति एक्स्ट्रीम् एथिसम् इत्युक्ते तीव्र नास्तिकः। जैन तावत् तीव्रं नास्ति, तत् मध्ये आगच्छत्। तदनन्तरं तो चार्वाक बुद्ध जैन, तदनन्तरम् आगतः आस्तिके तर्कशास्त्र सांख्य पूर्वमीमांसा इति। एतत्तु ब्राड् डेफिनेशन् अस्ति। परन्तु सनातन धर्माणां कृते चार्वाक बुद्ध महावीर नास्ति। तदर्थं ते के कृतवन्तः? ते वैशेषिकता आरब्धः। वैशेषिक न्याय निरीश्वर सांख्य कृतवान्। ईश्वर सांख्य तो ते तु पूर्वं सनातन धर्माणां कृते ते तु पूर्वं नास्तिकदर्शनं विहाय एव तस्य विभाजनं कृतवान्। तो तर्कशास्त्रे एव वैशेषिक न्याय इति आगच्छति। तो तर्कशास्त्रस्य एव विभजनमस्ति। वैशेषिक इति कन्नाड ऋषि कृतमस्ति। तस्य किञ्चित् भिन्नमस्ति नैयायिक। गौतम ऋषिस्य दर्शनं किञ्चित् कन्नडं किञ्चित् भेदमस्ति, परन्तु तस्य लक्ष्यम् एकमेव अस्ति। तदेव कारणेन ते द्वयोपि तर्कशास्त्रे आगतः। तदनन्तरं सांख्ये इत्युक्ते तत्र द्वयोपि योगमस्ति, परन्तु द्वयोपि पतञ्जलि महर्षे एव रचितमस्ति। तत्र तु वैशेषिकानां कृते एक विशेष पदार्थ अस्ति, आनन्दः, सच्चिदानन्द इति, ब्लिस् इति कथयति। तो सर्वम् अन्ते तु
तदेव प्राधान्यमस्ति। परन्तु न्यायशास्त्र न्याय एंड वैशेषिक टू पैरेलल्स या तो न्याय वैशेषिक समानमेव, किंचित किंचित अत्र तत्र किंचित भेदमस्ति, परन्तु तस्य उद्देश्यं समानमेव अस्ति। सांख्य किंचित् अपि शास्त्रीयमस्ति। शास्त्रीयम् इत्युक्ते एक तस्य एक प्रक्रिया अस्ति। जगत् कथम उद्भवं, तस्य एकमेक पदार्थात् कथम एकमेव आगतः, हिरण्यगर्भं प्रकृत्यात् पंच सूक्ष्म भूतात् पंच स्थूल तन्मात्रा, तदात् आकाशात् वायु एत एक प्रक्रिया अस्ति, कथं तस्य मॉडिफिकेशन भवति। रसायनशास्त्रे एव समानमेव अस्ति, तस्य एक लॉजिक अस्ति, तदेव सांख्य फिलॉसफी इति कथयति। तेषामपि विभागं द्वयम् अस्ति। एकम् अस्ति निरीश्वर सांख्य, अन्यदस्ति स्व ईश्वर सांख्य। तो एतत् सर्वं तो स्पिरिचुअल साइंस इत्युक्ते आस्तिकदर्शने तु प्राधान्यम् एतदेव अस्ति, यत् ते त्यजति, ये द्रष्टव्यं नास्ति, दृग्दृश्य विवेकम् इति कथति खलु। तो दृक् इति तु एकमस्ति, जगत् इत्युक्ते दृश्यं, परन्तु ते दृश्यं द्रष्टुम् एक दृष्टि आवश्यकं, तदेव अस्ति दृग्दृश्य विवेकम् इति। तदेव अस्ति सांख्यं विशेषणम्। अन्यत् अस्ति वेदं। वेदस्य तु बादरायणमुनि विभाजनं कृतवान्, परन्तु तस्य विषकलनं तस्य अहं चिन्तयामि एतत् सर्वम् एतत् सर्वं कोऽपि भेदः नास्ति। एतत् नास्ति कनद ऋषि, गौतम ऋषि, पतञ्जलि, जैमिनी, एतेषां कोऽपि स्पर्धा अस्ति तावत् नास्ति। तो विषयं सर्वम् एकमेव अस्ति, परन्तु एकमेकं ऋषियात् एकमेकं तस्य विभागे तस्य स्पेशलाइजेशन करोति इति अहं चिन्तयामि। जैसा मेडिकल साइंस में तो सब ऑर्गन्स के बारे में सब लोग तो पढ़ ही लेते हैं, बट कोई होता है कोई एक चीज के ऊपर फोकस कर लेता, तावत् एव एकमेकं दर्शनम् अभवत् इति अहं चिन्तयामि। तो वेदापि बहु बृहत् अस्ति, तो तस्य पूर्वं वेदस्य तु विषकलनम् एकं कर्तुं न शक्नोमि। तदर्थं जैमिनी कर्मकाण्डे स्पेशलैजेशन् कृतवान्, वेदव्यासं वेदान्ते उपनिषद् ब्रह्मसूत्रं लिखितवान्। परन्तु तदेव ते कर्मकाण्डानां कृते पूर्वमीमांसा प्राधान्यम् अस्ति, तस्य वेदान्तिनां कृते उत्तरमीमांसा अस्ति। परन्तु एक बृहत् कार्यं तु आदिशङ्कराचार्य कृतवान्। एतत् सर्वं गृहीत्वा तो कोऽपि अंशः न त्यजित्वा ते एक सोपानं कृतवान्। तो ऑल इंक्लूसिवनेस बोल सकते हैं, जैसा उसको द्वैतम, विशिष्ट द्वैतम, उसके बाद पहले सांख्या, फिर द्वैतम, फिर उसके बाद विशिष्ट अद्वैतम, फिर अद्वैतम, ऐसा एक एक करके लेके आके he took it to the logical conclusion that everything is one. तदर्थं तो
को भी वो अद्वैत तक लेके जाते शंकराचार्य फिलोसफी. आई थिंक दैट इज दिस ग्रेटेस्ट ग्रेटनेस ऑफ शंकराचार्य. ही मेड इट एवरीथिंग ऑल इन्क्लूसिव. तो एतदपि अहमपि चिन्तयामि एतत् सर्वं तु कोऽपि अन्य अन्य दर्शनं नास्ति, परन्तु एकमेव दर्शनस्य अन्य अन्य क्या बोल सकते, जैसा जैसे एक ही आदमी का अलग अलग personality. हाँ। I can see him as a student, I can see him as a brother, I can see him as a brother. धन्यवाद. उत्तमः महोदय, यतोहि अहम् एकः पुत्रः अपि अस्मि, अहं पिता अपि अस्मि, अहं बालकः अपि अस्मि, अहं नागरिकः अपि अस्मि। अर्थात् भिन्न भिन्न स्थानेषु मम कर्तव्यं भिन्न भिन्न सन्ति। एतदर्थमेव ये कृत्वा एव किं सर्वेषामेव सङ्ग्रहं वा संक्षेपीकरणं तदेव शङ्कराचार्यः कृतवान्। किन्तु आदिशंकराचार्य महत्त्वम् अस्ति. ते ते तु अद्वैते कथयति कि कर्मं न करणीयं, तत्र द्वैतं नास्ति, तत्र ईश्वरः नास्ति. परन्तु शंकराचार्य स्वयमेव बहूनि स्तोत्राणि लिखितवान् अस्ति, बहूनि पूजा यज्ञानि कृतवान्, स्वयमेव कृतवान्. तदेव अहं चिन्तयामि, तत् एकं स्तरम् अस्ति. तो यद् ये कृते मननम् आवश्यकं. तदेव अहं चिन्तयामि, बुद्ध अपि समानमेव आसीत्. तस्य काले तु ते अपि वेदं सर्वं जानीमः, परन्तु तत् समये तु बहूनि जनाः सम्यक् तस्य अवलोकनं न कृतवान्. क्या बोलते, उनको जो प्रॉब्लम सॉल्व करना था वो प्रायोरिटी था वो टाइम पे. समानमेव अहं चिन्तयामि, शङ्कराचार्यस्य काले अपि जनाः सर्वं कर्ममेव लोगों का, तो उसके लिए वो मध्यम मार्ग दिखाया. और जैसा शंकराचार्य के टाइम पे लोग कर्म करते गए, यज्ञ करते गए, लेकिन पता नहीं था किस लिए कर रहे थे. तो वो टाइम पे जरूरी था उपनिषद का ज्ञान देना. अत्र धन्यवाद महोदय। और अत्र जब कोई अहम् कुछ कर एकां नहीं रहा था, तभी शायद कनाडा ने जो किया था वो तभी जरूरी था वो. हाँ बिल्कुल बिल्कुल। अत्र अहम् एकां वार्ताम् अत्र वक्तुम् इच्छामि। भवन्तः पश्यन्तु, यदि वयं मुख्यतया प्रमुखतया न्यायशास्त्रस्य उपरि दृष्टिपातं कुर्मः, तर्हि अस्माकं ज्ञाने आगच्छति यत् 1000 एडी, अर्थात् 1000 एडी पूर्वे अपि च तस्य पश्चात् भिन्न भिन्न न्याय सन्ति। एकः अस्ति प्राचीन न्यायः, अग्रे अस्ति नव्य न्यायः. इति न्यायशास्त्रस्य विधिद्वयम् अस्ति. तो
कः भेदः अस्ति तस्य विषये अहं किञ्चित् अत्र वक्तुम् इच्छामि। तत्पश्चात् वयम् अनुभवभ्रातरं प्रति कौशलभ्रातरं प्रति अपि गमिष्यामः। तो 1000 एडी इत्यस्य पूर्वे यः न्यायः अस्ति तस्य नाम अस्ति प्राचीन न्यायः। तत्र अस्ति तत्त्वमीमांसा, अर्थात् जानने योग्यं ज्ञातुं योग्यं किमस्ति, अर्थात् अस्माकं ज्ञान योग्यं किमस्ति इति यो विशेष्य इति एव तत्र विशेषता आसीत्। तस्य नाम अस्ति प्रमेयमीमांसा। वयं किं किं ज्ञातुं शक्नुमः, किन्तु 1000 एडी पश्चात् अस्ति नव्य न्याय, अर्थात् तस्य ज्ञानस्य पार्श्वे गमनस्य साधनानि कानि सन्ति, कथं वयं तस्य ज्ञानस्य समीपे गमिष्यामः, अर्थात् प्रमाण मीमांसा। तो 1000 एडी पूर्वे प्रमेय मीमांसा अर्थात ज्ञानस्य योग्यं किमस्ति, तो 1000 एडी पश्चात् अस्ति प्रमाण मीमांसा, अर्थात उस ज्ञान तक पहुंचने के साधन कौन कौन से हैं ये जानने की बात थी। अस्तु, अब अधुना किमस्ति, एकं बहु वात्सायन अस्ति न्यायदर्शनस्य एकः बहु प्रमुखः मुनिः, यः सूत्रं लिखितवान् अपि भाष्यमपि लिखितवान्। सः बहु सम्यक्तया वदति, प्रमाता प्रमेय प्रमाण प्रमीति इति चतुर्षु तत्वेषु सम्पूर्णं संसारः समाहितः। प्रमाता प्रमेय प्रमाण प्रमिति। प्रमाता कः? यह व्यक्ति, यह ज्ञातुम् इच्छति, सः प्रमाता। प्रमेय कः? यह विषयः, सः व्यक्ति किं ज्ञातुम् इच्छति, सः व्यक्ति यत् किञ्चिदपि ज्ञातुम् इच्छति तत् अस्ति प्रमेयः, जानने योग्य विषयः। प्रमाण, केन माध्यमेन विषयं प्रति गमिष्यति तत् अस्ति प्रमाण। अत्र अस्ति प्रमीति, यत् किञ्चिदपि ज्ञानम् अभवत् तत् अस्ति प्रमीति। तो प्रमाता प्रमेय प्रमाण प्रमीति। पुनः वदामि, प्रमाता यः ज्ञातुम् इच्छति, प्रमेय यः ज्ञान योगस्य विषयः अस्ति, सः किं ज्ञातुम् इच्छति, प्रमाण कस्य साधनस्य प्रयोगं कृत्वा सः विषयं प्रति गमिष्यति, तत् प्रमिति अस्ति ज्ञात्वा ज्ञानं किम् अस्ति, तत् ज्ञानं किम् आसीत्। तो इति एव अस्ति। तो न्याय दर्शने अपि च वैशेषिक दर्शने कः भेदः अस्ति? न्याये तार्किक दर्शनः अस्ति, न्याय तर्कस्य प्रयोगं करोति ज्ञान पर्यन्तं गमनस्य कृते, किन्तु वैशेषिक किं करोति, वैशेषिक प्रश्नं करोति यत् ज्ञानस्य योग्यं के विषयाः सन्ति, अर्थात यथा अस्य संसारस्य निर्माणं कथम् अभवत्, कानि पदार्थानि एतस्मिन् संसारे विद्यमानतः सन्ति, अस्य प्रकारस्य जिज्ञासा वैशेषिक दर्शनं करोति, अपि च तर्कस्य प्रयोगः न्यायशास्त्रं करोति। तो एकम् अहं सामान्यम् उदाहरणं दास्यामि प्राचीन न्याय अपि च नव्य न्यायस्य। प्राचीन न्यायस्य भाषा अस्ति, घटोऽस्ति, मम पुरतः एकः घटः अस्ति। तर्हि प्राचीन न्याय मध्ये मुनिः किं कथयति, घटोऽस्ति एतत् उक्तवान्। किन्तु यदा वयं श्रुतवन्तः घटोऽस्ति, तर्हि अस्माकं सम्पूर्ण जिज्ञासा समाप्ता जाता वा? न। अरे, घटस्य मृत्तिकायाः अस्ति वा स्वर्णस्य अस्ति, घटस्य स्वभाव किम् अस्ति, घटे किम् अस्ति किं नास्ति, अर्थात् अनेक प्रश्नाः अधुना अपि अनुत्तरिताः सन्ति। तर्हि नव्य न्याये एक परिमार्जित संश्लेषित अपि च बहु किं संशय रहित भाषायाः प्रयोगं करोति च वदति, घट प्रकारत्वं समवाय संसर्ग धर विशेषत्वं ज्ञानम घटः। अर्थात घट प्रकार, अगर हम हिंदी में बोले, घट प्रकार में समवाय संसर्ग से जो घटत्व नामक विशेष होता है, उस ज्ञान के होने से घट कहते हैं।
अर्थात घट नामक विशेष में घटत्व नामक विशेषण जब समवाय संबंध से रहता है, हम उसको घट कहते हैं। तो अस्य प्रकारस्य संशय रहितम ज्ञानम, अधुना संशय नास्ति, घट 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 घटे किमस्ति, घटत्वम अस्ति। तो इति अस्ति भिन्न भिन्न भाषा शैली इति प्रयोगः अस्ति। यत वयं नव्य न्याय विषये ज्ञातुं शक्नुमः। प्राचीन न्याय सरल भाषा अस्ति, किन्तु नव्य न्याय किञ्चित् कठिनं प्रतीयते। तो इति अहं किञ्चित् अपि कक्षायां ज्ञातवान् अस्मि, तर्हि अहं चिन्तितवान् कि भवद्भिः सह चर्चा करणीया अस्ति। अस्तु, भवन्तः ज्ञातवन्तः न नव्य न्याय प्राचीन न्याय भेदः कः अस्ति, कुछ समझ में आया ना? तो हाँ, पता है आप हाँ, मुझे भी वही लगता जी। है, जैसा जैसा ये जिज्ञासा ही ये सब दर्शन का कारण होता है। तो यदि जैसा मेरा अगर जिज्ञासा उतना ही है तो चारवाका तक ठीक है मेरे लिए। अगर मेरे को सिर्फ अर्थ और काम करना है तो चारवाका ठीक है मेरे लिए। और धर्म की तरफ जाना है तो बौद्ध जैनिज्म ठीक लगता है। फिर उससे भी आगे मोक्ष तक जाना है तो बाकी सब वैशेषिका नैयायिका एक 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 करके आगे आगे जाके अद्वैत तक जा सकते। तो जितना मेरा जरूरत है उतना तो षट दर्शन मतलब सब रेडी करके दिया हुआ है। मेरा जो जरूरत के अनुसार मैं चयन कर सकता उसका। एंड शंकराचार्य ने भी वही किया है। तो उसको आगे तक लेके जाके एक ऐसे पॉइंट तक लेके गए तो पूरा ट्रांसफॉर्मेशन हो गया कि वो लास्ट में अद्वैत जानने के बाद और कोई जानने जैसा कुछ बाकी रहा नहीं ना। यत् ज्ञात्वा और कुछ सवाल तो जैसा आपने बोला था कार्य कारण सिद्धांत। अभी घट आया तो घट कहाँ से आया, मुत्ती का कहाँ से आया, तो कार्य कारण सिद्धांत। तो जो एक एंड पॉइंट पे जो पहुंचता है वही अद्वैतम है। तो जहाँ पे वो चिकन एंड एग वाला प्रॉब्लम सॉल्व हो जाता है। तो इसीलिए मुझे लगता है ये कोई अलग अलग दर्शन नहीं है। ये सब एक इवोल्यूशन है। एक से एक आगे स्टेप्स करते गए। जहाँ पे चारवा का रुका वहां पे बुद्ध एक स्टेप आगे गया। जब बुद्ध एक स्टेप आगे गया वहाँ कनाडा एक स्टेप आगे गया। और कभी कभी समाज में ऐसे सिचुएशन आ जाता, कभी एक स्टेप पीछे भी आना पड़ता है। इति अस्ति एव। किन्तु अधुना भवतः पार्श्वे कोऽपि भवतः समाजे कोऽपि चार्वाकः दृश्यते खलु? सर्वे अस्ति। अधुना अधिकम् कैसे यावत् जीवेत् सुखं जीवेत्, तृणं कृत्वा घृतं पिबेत्, देहि भस्मीभूतस्य पुनरागमनः कुतः। क्या बोला है, किम उक्तवान् खलु वो। कहाँ तो आने वाला है, ये जितना खाना है खाओ। अगर ज्यादा ही दुनिया बिगड़ गया तो फिर वो क्लीनिंग प्रोसेस फिर से वापस से नीचे से स्टार्ट करना पड़ता है ना। तभी अद्वैतम बोल के फायदा कुछ ये नहीं ना। दैट्स व्हाट विवेकानंद सेड नो, ही वांटेड टू स्प्रेड अद्वैता एवरीवेयर, बट इतना गरीबी देखा तो बोला अभी तो पहले तो गरीबी मिटाओ, उसके बाद अद्वैतम पढ़ाएंगे ना। हाँ बिल्कुल। तो कर्मकांड एक माध्यम साधन हो सकता है, किंतु साध्यम कर्मकांड नास्ति। कर्मकांड करके भी तो आत्मा की शांति ही पानी है ना, मोक्षत्व की प्राप्ति ही करनी है ना। तो वो कर्म से नहीं होगा। हम बात कर रहे थे कर्म से भी संन्यास लेना होगा, तब जाके उस मोक्ष की प्राप्ति होगी। आप बता रहे थे इसीलिए तो कर्म से भी संन्यास धर्म अर्थ काम मोक्ष दिया है ना। जब तक जैसे अर्थ बेसिक नेसेसिटी जब पूरा नहीं होगा तो तुम्हारा, फिर तुम जिज्ञासु कैसा बनेगा। तुम भूख लगी है तो तुम यू कैन नॉट थिंक अबाउट एनीथिंग एल्स। तो तभी तो अर्थ कमाना ही पड़ेगा ना। हाँ
और जब जरूरत की चीज मिल गया तभी तो काम, उसके बाद धर्म के बारे में सोचेगा। अगर नहीं है तो फिर बैग बोरो स्टील। सत्यम इति अस्ति चार्वाकस्य दर्शनम। कुछ मैरी कहते हैं उसमें, ब्रेड मैरी कुछ नजर आ, कुछ ब्रेड अल्कोहल मैरी, कुछ ऐसा अंग्रेजी में पदावली है उसके लिए। हाँ वुमेन एंड वाइन। हाँ ऐसा कुछ है वो। मैंने सुना, वो फिलोसफी वाले बता रहे थे कि हम तो ऐसा पढ़ते हो। अच्छा ठीक है, तुम लोग पढ़ते हो तो उनको अंग्रेजी में ही पढ़ाते हैं दर्शन, तो वो उसको पढ़ पढ़ के आए थे। लेकिन संस्कृत पढ़ने के लिए फिर हमारे पास ही आते हैं कि न्याय बताओ क्या है। बोले हमें भी नहीं पता न्याय क्या है, हम भी जूझ ही रहे हैं न्याय सूत्र के साथ। तो तो क्या हुआ कि बडवाल महोदय न्याय और वैशेषिक दोनों दर्शनों को मिला करके अनेक पुस्तकों की रचना हुई। उनमें से एक पुस्तक है तर्क संग्रह, अन्नम भट्ट ने लिखा, और तर्क भाषा भी उनमें से एक पुस्तक है। हाँ, जिसको जिसको पढ़ने मात्र से दोनों दर्शनों का बोध हो जाता है। तो वो हमारे सिलेबस में है तर्क संग्रह, वयं पठामः तर्क संग्रहम। हाँ बहु रोचकः किंतु क्लिष्टः अपि अस्ति। समझ में नहीं आती कभी कभार। तो संस्कार अस्माकम आचार्य कथयति, कुछ कुछ हो रहा है, बोले हाँ उतना काफी है, कुछ कुछ होने दो फिर बहुत कुछ होगा।